दुर्गा सप्तशती अष्टम अध्याय। ध्यानम्। अरुणा करुणात्रंगिताक्षी धित्पाशांकुशबाणचापहस्ताम् अनिमादिभिरावृता मयूखे रहमित्येव विभाव्ये भवानीम्। ऋषिरुवाच। चण्डे च निहते दैत्ये मुण्डे च विनिपातिते बहुलेषु च सैन्येषु क्षयितेषु सुरेश्वर ततः कोपराधीन चेताः शुम्भः प्रतापवान् उद्योगं सर्वसैन्यानां दैत्यानामादिदेशः अद्य सर्वबलैर्दैत्याः षड्शीतिरुदायुधाः कम्बुना चतुर्शीतिर्निर्यान्तु स्वबलैर्वृताः कोटिवीर्याणि पञ्चाशत्सुराणा कुलानि वै शतं कुलानि धौम्राणा निर्गच्छन्तु ममाज्ञया काल का दौर्हरिद मौर्याः कालकेयास्तथा सुराः युद्धाय सज्जा निर्यान्तु आज्ञया त्वरिता मम इत्याज्ञाप्यासुरपतिः शुम्भो भैरवशासना निर्जगा महासैन्यसहस्रैर्बहुभिर्वरिता आयान्तं चण्डिका दृष्ट्वा तत्सैन्यमति भीषणम् ज्यास्वनयः पूर्यामास धरणी ज्ञान्तरम् ततः सिंहो महानादमतीव कृतवान् नृप घण्टास्वनेन तन्नादमम्बिका चोपबृंहयत् धनुर्जासिंह घण्टाना नादापूरितदिनमुखा निनादैर्भीषणयः काली जिज्ञे विस्तारितान्ना आयान्तं चण्डिका दृष्ट्वा तत्सैन्यमति भीषणम् ज्यास्वनयः पूर्यामास धरणी ज्ञान्तरम् ततः सिंहो महानादमतीव कृतवान् नृप घण्टास्वनेन तन्नादमम्बिका चोपबृंहयत् धनुर्जासिंह घण्टाना नादापूरितदिनमुखा निनादैर्भीषणयः काली जिज्ञे विस्तारितान्ना यस्य देवस्य यद्रूपं यथाभूषणवाहन् तद्वदेव हि तच्छक्तिर्सुरान् योद्धुमाय हंसयुक्तविमानाग्रे साक्षसूत्रक मण्डलुआ आयाता ब्रह्मणः शक्तिर्ब्रह्माणि साभिधीयते माहेश्वरी वृषारूढ़ा त्रिशूलवरधारिणी महाहिवलया प्राप्ता चंद्ररेखा विभूषणा कौमारी शक्तिहस्ता च मयूरवरवाहना योद्धुमभ्यायो दैत्यानम्बिका गुहरूपिणी तथैव वैष्णवी शक्तिर्गरुडोपरि संस्थिता शंखचक्रगदा शानगखड्गैः स्ताभ्युपाय यज्ञवाराहमतुलं रूपं या बिभ्रतो हरेः शक्तिः साप्यायो तत्र वाराही बिभ्रति तनूम् नारसिंही नृसिंहस्य बिभ्रति सदृशं वपुः प्राप्ता तत्र सटाक्षेपक्षिप्त नक्षत्र संहतेय वज्रहस्ता तथैवेन्द्री गजराजोपरि स्थिता प्राप्ता सहस्रन्यना यथा शक्रस्तथैव सा ततः परिवृतस्ताभिरीशानो देवशक्तिभिः हन्यन्तां सुराः शीघ्रं मम प्रीत्याः चण्डिकाम् ततो देवी श्रीरात्तु विनिष्क्रान्ताति भीषणा चण्डिका शक्तिरत्युग्रा शिवाशतनिनादिनी सा चाह धूम्रजटिलमीशानं प्राजिता दूत त्वं गच्छ भगवन् पार्श्वं शुम्भनिशुम्भयोः ब्रूहि शुम्भन् निशुम्भन् च दानवावतिगर्वितो ये चान्ये दानवास्तत्र युद्धाय समुपस्थिताः त्रैलोक्यमिन्द्रो लप्ता देवाः सन्तु हविर्भुज यूयं प्रयात पाताल यदि जीवितुमिच्छत् बलावलेपादत् चेत् भवन्तो युद्धकाङ्क्षिणा तदा गच्छत् तृप्यन्तु मच्छिवाः पिशितेन वः यतो नियुक्तो दौत्येन तया देव्या शिवः स्वयं शिवदूतीति लोकेऽस्मिंस्ततः सा ख्यातिमागता तेऽपि श्रुत्वा वचो देव्याः शर्वाख्यातं महासुराः अमर्षापूरिता जगमुर्यत्र कात्यायनी स्थिता ततः प्रथमेवाग्रे शर्शक्तिरिष्टिवृष्टिभ्यः ववर्षुरुद्धतामर्षास्ता देवी मरार्या सा च तान् प्रहितान् बाणांशूलशक्तिपर्श्वधान् चिच्छेद लील्याधमात् धनुर्मुक्तैर्महेशुभे तस्याग्रतस्तथा काली शूलपातविदारितान् खट्वांग पोथितांश्चारीन् कुर्वती व्यचर्तदा कमण्डलुजलाक्षेपहत्वीर्यान् हतौजसा ब्रह्माणि चाक्रोच्छत्रून् येन स्म धावति माहेश्वरी त्रिशूलेन तथा चक्रेण वैष्णवी दैत्याञ्जघान कौमारी तथा शक्त्यातिकोपना ऐन्द्रिकुलिशपातेन शतशो दैत्यदानवाः पेतुर्विदारिताः पृथ्व्या रुधिरोक् प्रवर्षिणा
तुण्डप्रहारविध्वस्ता दंष्ट्राग्रक्षत्वक्षसा वाराहमूर्त्या न्यप्तंश्चक्रेण च विदारिताः नखैर्विदारितांश्चान्यान् भक्षयन्ति महासुरान् नारसिंही चचाराजो नादापूर्ण दिगंबरा चण्डाट्टः सैरसुराः शिवदूत्यभिदूषिताः पेतुः पृथिव्या पतितांस्तान् शखादात् सा तदा इति मातृगणां क्रुद्धं मर्द्यन्तं महासुरान् दरिष्ट्वाभ्युपायैर्विविधैर्नेषुर्देवारिसैनिका पलायनप्रान् दृष्ट्वा दैत्यान् मातृगणार्दितान् योद्धुमभ्यायो क्रुद्धो रक्तबीजो महासुरः रक्तबिन्दुर्यदा भूमौ पतत्यस्य शरीरता समुत्पत्ति मेदिन्या तत्प्रमाणस्तदासुरः युयुधे स गदा पाणिरिन्द्रशक्त्या महासुरः ततश्चैन्द्री स्ववज्रेण रक्तबीजमताड्यत् कुलीशैनाः तस्याशु बहु सुस्राव शोणितम् समुत्तस्थुस्ततो योधास्तद्रूपास्तत्पराक्रमा यावन्तः पतितास्तस्य शरीराद्रक्तबिन्दवः तावन्तः पुरुषा जातास्तद्वीर्यबलविक्रमा ते चापि युयुधुस्तत्र पुरुषा रक्तसंभवाः समं मातृभिरत्युग्रशस्त्रपातातिभीषणम् पुनश्च वज्रपातेन क्षत्मस्य शिरो यदा ववाह रक्तं पुरुषास्ततो जाताः सहस्रशः वैष्णवी समरे चैन चक्रेणाभिजघान हा गद्या ताड्यामास ऐन्द्री तम सुरेश्वरम् वैष्णवीच कृभिन्नस्य रुधिरस्राव संभवैः सहस्रशो जगद्व्याप्तं तत्प्रमाणैर्महासुरया शक्त्या जघान कौमारी वाराही च तथासिना माहेश्वरी त्रिशूलेन रक्तबीजं महासुरम् स चापि गद्या दैत्यः सर्वा एवाहन् पृथक् मातः कोपसमाविष्टो रक्तबीजो महासुरः तस्याः तस्य बहुधा शक्तिशूलादिभिर्भुवि पपात यो वै रक्तौघस्तिना संच्छत्सोऽसुरा तैश्चासुरा सरिक्सम्भूतैर्सुरैः सकलं जगत् व्याप्तमासीत् ततो देवा भयमाजग्मुरुत्तमम् तान् विषण्णान् सुरान् दृष्ट्वा चण्डिका प्राह सत्वरा उवाच काली चामुण्डे विस्तीर्णं वदनं कुरु मच्छस्त्रपात सम्भूतान् रक्तबिन्दून् महासुरान् रक्तबिन्दोः प्रतीच्छ त्वं वक्त्रेणानेन वेगिना भक्षयन्ति च रणे तदुत्पन्नान् महासुरान् एवमेष क्षय दैत्यः क्षीणरक्तो गमिष्यति भक्ष्यमाणास्त्वया चोग्रा न चोत्पत्स्यन्ति चापरे इत्युक्त्वा ता ततो देवी शूलेनाभिजघान्तम् मुखेन काली जगृहे रक्तबीजस्य शोणितम् ततोऽसावाजघानात् गद्या तत्र चण्डिकाम् न चास्या वेदना चक्रे गदापातोल्पिकाम्पि तस्याः तस्य देहात्तु बहु सुस्राव शोणितम् यतस्ततस्द्वक्त्रेण चामुण्डा सम्प्रतीच्छति मुखे समुद्गता येस्या रक्तपातान् महासुराः तांश्चखादात् चामुण्डा पपौ तस्य च शोणितम् देवी शूलेन वज्रेण बाणैर्सिभिरिष्टिभ्यः जघान रक्तबीजं त चामुण्डापीत शोणितम् स पपात महीपृष्ठे शस्त्रसंघस्माहता निरक्तश्च महीपाल रक्तबीजो महासुरः ततस्ते हर्षमतुलं वापुस्त्रिदशानृप तेषा मातृगणो जातो ननर्ताश्रिमदोद्धता इति श्रीमार्कण्डे पुराणे सावर्णिके मन्वन्तरे देवीमाहात्म्ये रक्तबीजवधो नामाष्टमोऽध्यायः।